पान सयतङ एक धम्म වगग धम्सतङ सावाथय एकधम्मो भिक्खवे भावितो बहुले कथो महाफलो होति महानि संसो कथमु एकधम्मो आनापानसति कथं भाविता च भिक्खवे आनापानसति कथं बहुले कत कथमहफल होति महानि संसा इद भिक्खवे भिक्क अरण्य गतो वा रुखमूलगतो वा निसीदति वा निषीदति पलङ्कम् अभुजित्वा उजुङ्कायं परिधाय परिमुखं सतिं पठ्यत्वा सो सतो अस्य सती सति di gangwa asa santo di gang asa sami ti pajana nati. di gangwa pasta santo di gang pasta sami ti pajana ti rasangwa asa santo rasang asa sami ti pajana ti rasangwa pasta santo rasang pasta sami ti pajana nati. सभ्यकाय पाठिसंवेदि अस्य शिष्यामीति सिखति सभ्यकाय पाठिसंवेदि पश्य शिष्यामीति सिखति पश्चां भयङ्काय संहारं अस्य शिष्यामीति सिख्यति पश्चां भयंकाय प्रीतिपाठिसंवेदि अस्य शिष्यामि ते सिखति प्रीतिपाठिसंवेदि पश्च शिष्यामि ते सिखति सुखपाठिसंवेदि अस्य शिष्यामि ते सिखति सुखपाठिसंवेदि पश्य शिष्यामिति सिखति चित्तसंखारपाठिसंवेदि अस्य शिष्यामि ते kita सखाරपासवेदी pasසसाति siखतिsambahang kitaskhaangसाति siखति pasmbahang kitaskhaang pasස siसाति siखति किपासवेद अසसाति siखति kitapatiang wedidi pas siami ti sihatiti Abbib pemouda yang cing ases siami ti sihatiti Abi pemoda yang kitang pas siami ti sihatiti sama kitang ases siami ti sihatiti sama kitang pas siami ti sihatiti विमोचयञ्चित्तं अस्य शिसामिति सिख्यति विमोचयञ्चित्तं पश्य शिसा मीति सिखति अनिच्छानुपासि अस्य शिसा मीति सिखति अनिच्छानुपासि पश्य शिसामिति सिक्षति विरागानुपस्से अस्य शिसामिति सिक्खति विरागानुपस्से पश्च शिशामिति सिक्खति निरोधानुपस्से अस्य शिसामिति सिक्खति निरोधानुपस्से पश्चि शिसामिति सिक्खति पटनिसानुपा अस्य शिक्षामिति सिक्खति पठिनि सग्य पश्य शिष्यामीति शिक्षति एवं भाविता खभिक्षवे आनापान सति एवं बाहुलीकथामहाफलाहोति महानि संसति भुजङ्गसुत्तम् भाथ आनापाනසති भिखවේ भाාविता බहල කතා म පල होती महाනි සसा कथम भाविताच भिखවේ आनापाනසති කथම් බहල කතා महा පල होती महाने සसा इद भिक्षवे भिक्ष आनापान सति सागतं सति सम्भोजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामि आनापान सति सा गतङ्गेखा सम्भोज्झङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वसर्गपरिणामि एवं भिक्खवे पानापानसति एवं बहुलीकथामहाफलाहोति महानि संसाति शुद्धकसुत्तम् सावथ्यम् आनापानसति भिक्खवे भाविता बाहुलि कथा महफला होति कथं भाविता च भिक्खवे कथं कथा इद भिक्खवे भिक्क अरण्य गतो वा रुक्षमूलगतो वा पटिनिशग्गा नु पस्से अस्य शिष्यामीति सिक्षति पटिनी सग् नश्यि पश्य शिष्यामीति सिक्षति एवं भाविता ख भिक्खवे आनापान सति एवं बहुली कथा महाफलाहोति होति महानि, महा महानि संसा फलसूत्तम् भाविता बहुले कथा महाफलाहोति होति संसा कथं भाविता च भिक्खवे आनपानसति कथं बौलिकथा महाफलहोति महानिशंसार इद भिक्ष्वे भिक्वारण्यगतो वा रुक्षमूलगतो वा शून्यागारगतो वा पट्नि पस्य पश्य शिष्यामीति सिक्षति एवं भाविता ख आनापानसति एवं कथा महाफला होति महानिशंसार एवं भाविताय खभिःखवे आनापानसत्य एवं कथाय भिन्नं फलानां अन्यतरं फलं पाटिकङ्ख दिट्ठेव धम्मे अन्या सतिवा वा उपाधिशेषे अनागामिताति द्वितीयफलसूत्तम् आनापानसति भिक्षवे भाविता बहुले कथा महाफला होति महानिशंसा कथं भाविता च भिक्खवे आनापान सति कथं बाहुले कथामाफला होति महान् संसा। इद भिक्खवे भिक्क अरण्यगतो वा रुखमूलगतो वा पत्नी स गनु पश्य पश्यसि सामीति शिक्षति एवं भाविता ख भिक्खवे ආනාපානසති ඒවාම් බහුලි කතා मा පල होෝතිමहाනි සංසා ඒවම්भावितायख भිखවේ ආනාපානසතිය ඒවම් බहුලි කතායේ ස्य පල සත්තා නි සංසා පාටිකංखा පතම සත्य පල සත්තා නි සංසා दिट्टेव धम्मे पाटिगच् अन्यम् आराधेति नो चेत् दिट्टेव धम्ये पाटिगच्च अन्यं आराधयति अथ मरणकाले अन्यम् आराधेति नो चेत् दिट्टेव धम्ये पाटिगच्च अन्यम् आराधयति नो चेत् मरणकाले आरा अन्यम् आराधेति अथ पञ्चान्नं ओरं भाग्यानां संयोजनानां परीक्षया अन्तरा परिणिभायी होति उपाहच्य परिणिभायी होति असंखार होति ससंखार होति उद्धंसोतो होति अकनिठगामी ඒවාම් भाාවිතායක भිखවේ ආනාපානසතිය ඒවම් බවුලි කතාය ඉමේ සත්‍ය පළා සත්තානි සංසාපාටිකංखाති අරිට්ठ සුත්තං සාව්‍යයන් भावेथ नु त्वं मे भि॒खवे आनापानसतीन्ति एवं वृत्ते भगवन्तं अरिठो भगवन्तोचे अहंखो भन्ते भावे मे यथा कथं पनत्वङ्गरिट्ठे भावेसि आनापानसतीन्ति अतीतेषु मे भन्ते कामेषु कामच्छन्दोपहीनु अनागतेषु मे कामेषु कामच्छन्दो विगत अजत् बहिधा च मे धर्मेषु पठिगसंज्ञासु पठिविनीता सतो अस्य सामि सतोपश्यसामि एवं भन्ते भावेमि आनापानसती अथे सा आनापानसति आनापान सती निशा नथीति वदामि अपि च यथा आनापानसति वित्थरेण परिपूर्णा होति तन्सुना हि कथञ्च आनपानसति वित्थरतो परिपूर्णा हती भिक्खु अरण्यगतो वा रुखमूलगतो वा शून्यागरगतो वा पट्निषनु पश्य सिक्खति एवं खो अरिट्ठ आनापानसतिवित्तरेण परिपूर्ण होतिथि कपिन सूतम् सावथ्यम् तेन कोपनसमयेन आयास्मा महाकपि नु भगवतो अविदूरे निषिं होति पलङ्कम् अभुजित्वा उजुङ्कायम् पणिधाय परिमुखं सतिं पठित्वा अद्य साखो भगवा आयस्मन्तं महाकपिनम् अविदूरे निषिन्नं पल्लङ्कम् अभुजित्वा भुजुङ्कायं पनिधाय परिमुखं सतिं पठित्वा दिश्वान भिक्कु आमन्ते श्री पश्यत नो भिक्खवे एतस्य भिक्कु नु कायस्य इञ्जितत्तं वा फन्दितत्तं वा यदापि मयं भन्ते අස්මන්තම් පස මසංග ම्यවානිසින ඒකංवा රहනිසිन्නන් තදපि මයන්antaස අයස්මතු න පස මකායස injuතතgua පදිතවti යසभිखවේ සමධසभाාविතatta බहුලි කතතා නවකායස්ස ඉංජිතත්තැංවා හෝති පන්දිිතත්තංවා නැචිත්තස්ස ඉංජිතත්තැංවා හෝති පන්දිිතත්තංවා තස්ස සෝභික්කවේ भික්කු සමාධිස්සනිිකාමලාබි අකිච්චලා भीි අකසිරලාබී කතමස්සචභික්खවේ සමාධිස්සභාවිතත්ත බහුලි කතත්තා. නීවකායස්ස ඉංජිතත්තංවා හෝති පන්දිිතත්තංවා නැචිත්තස්ස ඉංජිතත්තංවා හෝති පන්දිිතත්තංවා ආනපාන සති සමාධස්සභික්කවේ භාවිතත්තා බහුලි කතත්තා නීවකායස්සේ ඉංජිතත්තංවා හෝති පන්දිිතත්තංවා නcita सइcitaතतवा होti පදිतවා කතම්भाविතच भිखව आන පානසති සමාධිමිකथම් බहුලිකත නවකා सइජතतवा होti පදිतංवा නචිතස්ස ඉංජිතත්තංවා හෝති පන්දිිතත්තැන්වා ඉදභිক্ষවේ भික්කු අරඥ ගතෝවා රකමೂල ගතෝවා සුඥාගාර ගතුෝවා පටිනින් සගගානු පස්ස පස්සසිಿසාමීති සිক্ষති ඒවම් භාවිතේක भිক্ষවේ. Quanනපනसाති සමdhiिමි ඒවම් බහුලි කतेේ නවkaය सइju wa होti පdita datangवा නcita सju wa होti පdhiवाti diපang आ පනसाති සमाध भক্ষව भाविত බව ක मහపල होති महाण සස කथම් भाविතच भক্ষව आना පනसाති समाधि කथම් බව मහపල होති महाण සංස इद भिक्खवे भिक्कु अरण्यगतो वा रुक्षमूलगतो वा शून्यागरगतो वा पट्नि सगा न सामीति सिक्षति एवं भावितो ख भिक्खवे आनापान समाधि एवं बहुलिकतो महाफलो होति महानिशंसु අහම්පි සුදම් भිক্ষවේ උබ්බේව සම්බෝධ අනවිසම්බුද්ध බෝධිසත්ෝව සමානෝ ඉමිනා විහාරේන බහුළං විහරමි තස්සමයිහම් भිক্ষවේ ඉමිනා විහාරේන බহুුලං විහරතු නවකායෝ කිළමින චක්කනි, अनुපාदायच में आසवेह चित्तंग विमुच्ची तासमाती है भिखවේ बिखपियाकं खेिए नेव में कायोग किलमेයනचखनी अनुපාदायच में आසवेही चित्तंग विमुच्चियाती

तस्मात् भिक्खवे भिक्खुपि आकाङ्क्ष्यय भीक्व अप्पठिकूले पठिकूलसञ्ज्ञी विहरयन्ति अयमेव आनापानसति सति मनसि कर्तवो तस्मात् इह भिक्खवे भिक्खुपी आकाङ्क्षेय पटिकूले अप्पठिकूलसञ्ज्ञि विहरयन्ति अयमेव आनापानसति समाधिसाधुकं मनसि का, का तस्मात्ह भिक्खवे भिक्कूपी आकाङ्क्षैः अप्पठिकूले च पठिक्कुले च पठिक्कूलसंज्ञिविहरे प्तिकुल यन्थि अयमेव तस्मात् भिक्खवे भිकපියාකන් खෙය පටිකුलेच අපටි कුलेचे අපටි कුල ස්nyiී විහරයන්ති අයමිवेේ තස්माතිය भිखවේ भිক্ষुපියාකන් खෙයේ අපටි कුලංच පටිකු ලංच තදुभයंa भිනිवाज්‍යව उपේක खविरियन සतों सपजानती අයමව तासमात्य भिखවේ बिखुपियाකं खෙिए विविचेवකාමही विवि्च කुसले धम्मेही सविता कं सविचार विवेकजाම්पीति सुुखं, पठमध्यानङ्गुपसम्पाद्य विहरे विहरेयन्ति अयमेव तस्मात् इह भिक्खवे भिक्खुपि आकाङ्क्षे ये वितर्कविचारानाङ्गुपशम अध्यत्तं सम्प्रसादनं चेतसो एको दिभावं अवितक्कं अविचारं समाधिजं प्रीतिसुखं द्वितीयज्ञानमुपसम्पाद्य विहरयन्ती अयमेवे तस्मादिह भिक्खवे भिक्षुपी आकाङ्क्षेये प्रीत्या च विरागा उपेकखोच विहरेयन् सतोच च सम्पजानु सुखं च कायेन पठिसंवेदेयम् යang අिया आචिकखाන්ति උपේකखෝसाතිमा सुखविियाරිती තජන upපසපජවරයति අයමवे ताස්माතිය भිखවේ බिखुපියකखෙயே सुखසचපන दुख सचපන උබ්බේවසෝමන सදෝමනसाන අथගமா अदुःखं सुखमुपेक्षा सति परिशुद्धिं चतुर्थ्यानमुपसम्पाद्य विहरयन्ति अयमेव तस्मात् इह भिक्खवे भिक्षुपि आकाङ्क्षेयशब्दस्वरूपसंज्ञानं समतिक्रमा पाटिगसञ्ज्ञानं अध्यगमानानन्तसञ्ज्ञानं अमनसिकारा अनन्तो आकाशोति आकाशानञ्चायतनमुपसम्पाद्य विहरयन्ति अयमेव तस्मात् ह्य भिक्खवे भिक्खुपि आकाङ्क्षेयशब्दसो आकाशानञ्चायतनं समतिकम् අත viஞානතිවිඥානංचाයතනංguපසම්පදජ වියරයන්ති අයමව තස්माතිය भිखවේ බිखපියකखය සබස විඥානංचाයතනන් සමතිකම නතිකංචීති आකචඥා යතනංguපසම්පජ්ජ වියරයන්ති අයම ताස්मातिය भिखවේ भिखुපियाkanखය සस आच canannyaयतan समतिකमम නිවसannyaනsannya යतනgu पसප्य වරයति අ आanaपाනसा समाधसाधකमමन सकातबबताස්माती भिखවේ Biखපියකखෙ සසoni wesannya nasannyaየතanන් सමติක sannyaවෙදතනිර धguපසපජවිරයanti ayaමana පනස සdhiසාधකම්මනසිकातभ एवं भाविते खभिःखवे आनपानसति समाधिम् एवं बहुलिकते सुखञ्च वेदनं वेदेति सा पजानाति अनाजोषितातिपजानाति अनभिनन्दितातिपजानाति दुःखञ्च वेदनं वेदेति सा अनिच्छाति पजानाति अनज्योषसिताति पजानाति अनभिनन्दिताति पजानाति अदुःखमसुखं वेदनं वेदेति सा अणिच्चाति पजानाति अनज्योषिताति पजानाति अनभिनन्दिताति पजानाति सुसुखं च वेदनं वेदयति विसंयुक्तो न वेदयति दुःखं च वेदनं वेदयति विसंयुक्तो न वेदयति अदुःखं सुखञ्च वेदनं वेदयति विसंयुक्तो न वेदयति शोकायपर्यन्तिकं वेदनं वेदय आयपर्यन्तिकं वेदनं वेदयामीति पजानाति जीवितपर्यन्तिकं वेदनं वेदय जीवितपर्यन्तिकं वेदनं वेदयामीति पजानाति आयस्य भेद उद्द जीवितपर्यादाना इदेव शब्दवेदयितानि अनभिनन्दितानि ीति भविष्यन्तीति प्रजानाति सेयथापि भिक्खवे तेलञ्च पठित्वा वाट्टीञ्च पठि तेलप्रदीपो धाये तस्यैव तेलस्य च वाट्टिया च पर्यादानाहारो निभाये एवमेव kho bhikkhave. ब ka paryananti kang वेදන वेදම आ paranti kang vedදන वेදමති පජනati ජීවිත paryanति kang वेදනवेදම ජීවි paryananti kang vedදangवेදමති පජනati අभද ఉදදන් ජීවිට parරිදana ඉදේව සබභ වේදයිතාන අනබිනන්ධිතාන සිති භවිස්සන්තිති පජනතිති අසුභසුතන් ඒකං සමයම් භගවා वेशाल्यां विहरति महावने कोटागारशालायां तेन खोपनसमयेन भगवा न अनेकपर्यायेण अशुभकथं कथयति अशुभाय वर्णं भासते अशुभभावनाय वर्णं भासति अथ खो भगवाभिक्को आमन्ते इच्छामहं भिक् खबे अध्यमासं पातिसाल लई चुंग नाम ही केन के उपसंकमिताबु अन्यत्र एकेन पिंडपातनी हरेकेनाथी इवं भंते तिखोते भिक्खु भगवतो पातिसुद्धा नासुद्धको चि भगवान तं अन्यत्र एकेन पिण्डपातनिहारकेन अथ खो ते भिखु भगवा अनेकपर्यायेण अशुभकथं कथयति अशुभाय वर्णं भासति अशुभभावनाय वर्णं भासतेति अनेकाकारवोकारम् अशुभभावनानुयोगमनुयुक्ता विहरन्ति ते इमिनाकायेन अट्टीयमाना हरायमाना जिगुच्छमाना सप्तहारकम्पर्यसन्ति दशपि भिक्कु एकाहेन सत्थम् आहरन्ति विशतिं पि एकाहेन एका हथम् आहरन्ति हिंसांपि भिक्कु एकाहेन सहरन्ति अथ खो भगवतः अध्यमासस्य अच्चयेन पठिसल्लानावुठितो आयस्मन्तं आनन्दं आमन्ते सी तनुभूतो विय भिक्खु संघोति तथा हि भन्ते भगवा भिक्कु न अनेकपर्यायेण अशुभकथं कथेति अशुभाय वर्णं भासति अशुभभावनाय वर्णं भासते ते च भन्ते भिक्खु भगवा खो अनेकपर्यायेण अशुभकथं कथेति अशुभाय वर्णं भासते अशुभभावनाय वर्णं भाषतीति अनेकाकारवोकारम् अशुभभावनानु विहरन्ति ते इमिना कायेन अट्टीयमाना हरायमाना जिगुच्छमाना सत्यहारकं परिषन्ति दशपि भिक्खु एकाहेन सत्थं आहरन्ति विंशतिं भिक्खु एकाहेन सत्थं आहरन्ति त्रिंशमपि भिक्खु एकाहेन सत्थं सत्थम् आहरन्ति साधुभन्ते भगवा पर्यायम् आचिक्षतु यथायं भिक्खु संगो अन्याय शण्ठ ते न आनन्द् यावति का भिक् कुवैशालिम् उपनिषय विहरन्ति ते शब्दे उपठनशालायां सन्निपातेहीति एवं भेतिखो आयास्मा आनन्द् भगवतो पठिश्रुत्वा यावति का भिक् कुवैशालिम् विहरन्ति ते शब्दे उपठनशालायां सन्निपातित्वा येन भगवा ते नुपसंखमी उपसंखमित्वा भगवन्तोचे सन्निपतितो भन्ते भिक्कुसङ्घो यः भन्ते निभन्ते भगवा कालं मन्यतिथि अथ खो भगवा येन उपठनशाला तेनुपशङ्कमी उपशङ्कमि त्वा पञ्च ते आसने निषेधि निसज भगवा भिक्को आमन्ते अयं पिखो भिक्खवे आनापानसति समाधिभावितो बाहुलिकौ सन्तो चेव पनीतो च चे। असे च च सुखो च विहारो उपन्नुप्पन्ने च पापके अकुशले धम्मेनसोऽन्तर्धापेति उपशमेति स यथापि भिक्खवे गिम्हानं पश्चिमे मासे उहतं रजो जलङ् तमे नमः अकाल मेघोष्ठानसौ अन्तर्धापेति उपशमेति एवमेव खुभिक्षवे आनापानसतिसमाधिभावितो बहुले कतो शन्तो पनीतो च अशे च सुखो च विहारो उपन्नुपन्नो च पापके अकुशले धाम्मि अन्तरधापेति उपसमेति भावितो बहुले कतो चेव चेवपनीतौ च चे असे चणकौ च सुखो च विहारो उप्पन्नुपन्नो च पापके अकुशले धाम् ठानसोऽन्तर्धापेथी उपसमेति कथं भावितो भिक्खवे आनापानसति समाधिकथं बहुलि कथ सन्तो चेवपनीतो च चे असे चणकौ च सुखो च विहारो उत्पन्नुत्पन्ने च पापके अकुशले धम्मेसोऽन्तर्धापेति उपशमेति इह भिक्खवे भिक्कु अरण्यगतो वा रुखमूलगतो वा शून्यगरगतो वा पटिनिषनु पश्य पश्यसि मेति सिखति एवं भावितु ख भिक्खवे आनापानसतिसमाधि एवं बहुलीकौ सन्तो चैव पनीतो च अशेषणकौ च सुखो च विहारो පන්නु ප्य चपाාපක අකුසල धම්ම ठනසो අන්तරधाපේथी වපසමති थी किම්बිලसුතන් ඒ अං සमයම් भगवा किම්බිලායං විहරති වේළුවනේ, तत्र खो आयस्मन्तं किं बिलम् आमन्तेसि कथं भावितो खो किं बिल समाधि कथं बहुले कतो महाफलो होति महानि संसोति एवं उत्ते आयस्मा किं बिलो तुह्नि अहो Du ko भाawa ayas mantang kimbilang a -si. Tatख भawa ayas mantang kim bilang a Tatख -si. भाawa ayas mantang kimbilang a Faथभावितख kimmbiले anak panनati sama di kaba kato මහපලෝ හෝති මहाනි සංසෝති තතිಯම්පිক্ষො ආයස්ම কিම්බිලෝතුुන්හි අහොසිී ඒවංවත්তেේ අයස්ම ආනందෝ ભගවන්තන් ඒතදවෝచे ඒතස්ස भගවා කාලෝ ඒතස්ස සුගෙতে කාලෝ यम् भगवा आनापान सति समाधिं भाषे ये भगवतो श्रुत्वाभिक् धारिषन्तीथि तेन आनन्द सुन हि साधुकं मनसि करोहि हि भाषिष्यामीति एवं भन्ते तिखो आयास्मा आनन्दो भगवतो पचोषि भगवा एतदवोचे कथं भावितो च आनन्दे आनापानसति समाधि समाधिः कथं बहुलीक महाफलो होतिमहानिशंसु इदानन्दे बिघ्वरञ्ज्यगतो वा रुक्षमूलगतो वा शून्यगरगतो वा पट्नि सगन् पश्यति पश्यसि समीति सिक्षति ඒවම්भाාවිටखො ආනන්ද ආනාපානසති සමාධි ඒවම් බෞුලි කතో මపලො හෝතිමहाනි සංසෝ යස්මින් සමයේ ආනන්දේ भික්කුදී ගංවා අస్සසන්తෝදී ගං අస్තසාමීති පජනාथి. दीर्घं वा पश्यन्तु दीर्घं पश्यसामीति पजानाति रस्सं वा अस्य सन्तु रं अस्य सामीति पजानाति रस्सं वा पश्यन्तु रस्य पश्यसामीति पजानाति शब्दकाय पटि संवेदि अस्य शिष्यामीति सिखति सब्दकाय पटि संवेदि पश्य शिष्यामीति सिक्षति पशं भयंकाय संखारं अस्य शिष्यामीति सिखति पश्यं भयंकाय संखारं पश्य शिष्यामीति सिखति काये कायानुपश्य आनन्द विकुतस्मिन् समये विहरति या तापि सम्पजानु <Sess> <Sess> विनयलोके अभिज्झादुमनः सङ् सङ्खि कायन्यतराहं आनन्द एतं वदामि यदिदं स पश्चासङ्गस्मात् आनन्दे काये कायानुपश्य भिक्कुतस्मिन् समये विहरति आතාපි සම්පජනो සතිमाවිනය ලෝකෙ අභिज්‍යාदෝමනසං යස්මින් සමයේ ආනන්ද भකුපීති පටිසංवेदी අසසිස්සාමීති සිखති පීති පටිसංवेदी පස सසාමීති සිखති सुुखसංवेदी අස सමති सखति सुखपाटसංवेदी පස सමති सखति कित संखරपाටसංवेदी අස सමති सखति कि सංखරपाටसංवेदी පස ससाමति सखति පසभयांච सखाර අස सिමति खति पश्यम्भयं चित्तसङ्कारं पश्यसि समीति शिक्षति वेदना सुवेदनानु पशि आनन्द् तस्मिन् समये विहरति आतापि सम्पजानो सतीमा विनय लोके अभिज्दो मनसं। सङ् एतं वदामि यदिदम् अशास पश्चासानं साधुकं मनसि कारं तस्मादिहानन्दवेदनासु वेदनानुपश्ये भिक्कुतस्मिन् समये विहरति आतापि सम्प जानो सतिमा विनीय යස්මින් සමයේ ආනන්ද भිකුචිත්ත පටිසංවේදී අස්සසිස්සාමීති සිক্ষති කිිත පටිසංවේදී පස්ස සිिස්සාමීති සිক্ষති අभිප්ප मෝදයන්චිත්තන් අසසිසාමීති සිক্ষති අभි්ප मෝදයන්චිත්තම් පස්සසිिස්සාමීති සිক্ষති samahan ci nga sesis mit ti sikhti samahan ci pas si mit ti si Wimo cayan ci nga se siisa mit ti si Wimo cayan cim pas siisa mit ti sikhti ci cita nu pas anande विकुतस्मिन् समये विरति या तापि सतिमा जानु सतीमा विनेय लोके अभिज्दोमनसङ्गीसहेतु नाहं आनन्द मुट्ट सति स असम्प जानस्य आनपान सति समाधिभावनं वदामि तस्मात् चित्ते चित्तानुपश्य भिक्खु तस्मिन् समये विहरति आतापि सम्भ जनो सतीमाविनय लोके मनसं। यस्मिन् समये आनन्द भिक्कु अनिश्चानुपश्य अस्य शिष्यामीति सिखति अनिच्चानुपासि पश शिष्या मिति सिखति विरागानुपासि अस्य शिष्या मीति सिखति विरागानुपासि पश शिष्या मिति सिखति निरोधानुपासि अस्य शिष्या मीति सिखति निरोधानुपासि पशिष्या मिति सिखति පටिනි සගගनු පස්ස අසසිසාමීති සිखති පටිනි සගගनු පස පසසිසාමීති සිखති ධම්ම සුधම්මාनු පස්ස ආනන්ද भකुතස්මन සමයේ වියරතිಯතාපि සම්පජनු සතිमाවිනය ලෝකෙ අभि්‍යාदෝමනසං, सोयन्तं होति अबिज्जा दोमनः सनं पहानं तम्पन्न्याय दिश्वा दिश्वा साधुकम् अजुपेक्षितो तस्मादिहान धम्मेषु धम्मनुपश्ये भिक्खु तस्मिन् समये विहरति आतापि सम्प सतिमा सतीमा विनेय लोके अबिज्जा दोमनः सन् से यथापि आनन्दे चातुं महापथे महापंशपुञ्जो पुरथिमाय चेपि दिशाय आगच्छे शकटं वा रथो वा उपहनतेव तं पंसुपुञ्जं पश्चिमाय चेपि दिशाय उत्तराय चेपि दिशाय दक्षिणाय चेपि दिशाय आगच्छेय शकटं वा उपहनतेव तं पंशुपुञ्जम् एवमेव खो आनन्द् भिक्कुकाये कायानुपश्य विहरन्तोऽपि उपहनतेव पापके अकुसले धम्मे वेदनासु वेदना सु धम्म्येषु धम्मानुपश्य विहरन्तोऽपि उपහනतेव पाप के अකුසले धම්මति एक धम्म වगगो පठमो तत्रुदधනङ एक धम्मोच बोज्झंगो सुद्धකं্चदुए පला රිठ කපිනෝ දීප අසුभाංකම් බිලන චාති ආනන්ද වගෝ इච්छානංගල සුත්තං ඒකං සමයම් භගවා ඉච්චා නංගලේ වියරති इච්චා නංගල වනසන්ඩේ ත්‍රකෝ භගවා भික්කු ආමන්තේසි ඉච්छාමහම්भිক্ষවේ ටේමාසම් පතිසල්ලීතුන් නම්මිකේන චිවපසංකමි තබ්බෝ අ්්‍යත්‍ර ඒකේන පිින්්ඩපාතනහාරකේනාති. एवं भन्तेति खो ते भिखु भगवतो पठिश्रुत्वा नास्तु क्वचित् भगवन्तमुपसंगमति अन्यत्र एकेन पिण्डपातनिहारकेन निहारकेन। खो भगवतश्च ते मासस्य अच्चयेन කටිසල්ලානාවට්ঠිත भික්කු ආමන්තේසි සचේෝ भිखවේ අ්‍යතිथिया පරිබ්බාජක ඒවම්පුूච්ச்சයුෙන් කතමින් අවසෝවි්‍යරන සමනොගෝතමු වස්සාවා සම්බවුලං ව්‍යසිති ඒවම් පुට්ठතුुම්හෙ भිক্ষවේ, स any्यති थyanaනම් परබජකන ඒවंambi්‍යකಯथे आපනसाති सමधिනख අ भगवाවawa සබවlang wiසිතිइදාහම්भිக்கවේ satu අසami satu පසமி दghanङवा अस santo दghan अසसामिति पජना दghanवापाස santo दghanपाසसामिति पජना পাट सggaनुपासी අ ससामिति पජना পাटि सञनुपासीपाස ससामिति पජनामी yang ngiतं भखवे सम्म वदमानो वदेय अर्यविहारो इति पि ब्रह्मविहारो इति पी तथा गतविहारो इति पी आनापानसति समाधिन् सम्म वदमानो वदेय अर्यविहारो इति ब्रह्मविहारो इति तथा गतविहारो इति पी येते भिक्खवे भिक्खु शेखा अपमत्तमानसा अनुत्तरं योगक्षेमं माना विहरन्ति तेषाम् आनापानसति समाधिभावितो बौलिकत आसवानङ्ख्याय संवर्तते ये च खोते भिक्खवे भिक्कु अर्हन्तो खीना स वुषितवन्तो कथकरणीया ओहितभार अनुपत्सदत्था परिखीन भव संयोजना संदन्य विमुत्था तेषाम् आनपानसति समाधिभावितो बाहुलिकत दिट्ठधमसुखविहाराय चैव संवर्ति सति सम्पजन्याय च යංහිතම්භික්್වේ සම්මා වදමානෝ වදයේ අරියවිහාරෝ ඉතිපි බ්‍රහ්මವ්‍යාරෝ ඉතිපි තතාාගතවිහාරු ඉතිපී ආනාපාන සති සමාධින් සම්මා වදමානෝ වදයේ අරියවිහාරෝ ඉතිපි බ්‍රহ්මವ්‍යාරෝ ඉතිපි තතාගතವ්‍යාරු ඉතිපිති काङ्खेयसूत्तम् एकं समयम् आयास्मालोमसभङ्गीषु सकेषु विहरति कपिलवत्थुस्मिन्निग्रोद्धरामि अथ को महानामो शक्यो येनायास्मा लोमसभङ्गिषु ते उपसंक्रमित्वा आयस्मं तं लोमशभङ्गीसङ्गवादयित्वा एकमन्तान्सीधि एकमन्तान्निसिखो महानामोषखो आयस्मन्तं तदवोचे सो एव नुखो भन्ते शेखो विहारो सो तथा උදವ අෝවසೇ කෝವහාරು අತಥගතವಯරತಿ නකො අಸමಹනාම ಸ್ವೇವසಕෝವහාರ ಸತಥගතವහාරು අක අಸමಹනාම ಸಕವර අෝತಥගතವහාරು ये ते आसो महानाम् भिक्कुशेखा अपमत्तमानसा अनुत्तरं योगखेमं पथयमाना विहरन्ति ते पंच निवर्णे पहाय विहरन्ति कथमे पञ्च कामच्छन्दनिवर्णं पहाय विहरन्ति व्यापाद व्यापादनिवर्णं धीनमिद्धनिवर्णं उद्धच्च कुक्कुच निवर्णं विचिकित्सा निवरणं पहाय विहरन्ति ये ते अवसो महानां भिक्कुशेखा मानसा अनुत्तरं योगक्षेमं पथयमाना विहरन्ति ते इमे पञ्च पहाय विहरन्ति यहचකෝත අවසෝමනාම भික්කු අරන්ත කියීනස්වාාව සිතවන්තෝ කතකරණिया පහිත भाාර අනුපත්ත සදත්තා පරිক্ষिන භවසංයෝජනා සම්මධ්ඥා විමුත්තා ඒ සම්පංචනීවරන පයින උච්චिන්න මූලා තාලාවත් කතා අනභාවකතා ආයතිං අනු පාද දම්මා කතමි පංචේ ආමච්චන්දනීවරනම් පයිනං උච්චින්න මූලං තාලාවත්කතං අනභාවකතං ආයතින් අනු පාද ධම්මන් ව්‍යාපාදනීවරනං තිීනමිද්ධනීවරනං උද්ධ්චකු ක්චනීවරනං විචකච්චානීවරනම් පහිනං උච්චिන්න මූළ තාලාවත්තු කතන් අනභාවකතංආයතින් අනුපාද දම්මන් यත අවසෝමහනාම බික්කු අරහන්තු කියනස්වාාවසිතවන්තෝ අතකරණිය ඔවහිත भाාර අනුපපත්ත සදත්තා පරිক্ষින භවසංයෝජනා සම්මධ්ඥා විමුත්තා තිසං එමේ පංචනීවරණ පහිනා උච්චන්න මූලා තාලා වත්තුකතා අනභාවකතා ආයතිං අනුපාද धම්මා තදමිනා පේතං අවස්ස මහනාම पर्याये न वेदितव्यं यथा अन्यो वशेखो विहारो अन्यो तथा गतविहारो एकमिदं आौसो महानाम। समयं भगवा इच्छा नङ्गले विहरति इच्छा नङ्गलवनसण्डे तत्र खो आौसु भगवा भिक्खु आमन्तेसि श्री इच्छामहं भिक्खवे ते मा सम्पतिसळयितुं नम्मिकेन च उपसंकमि अन्यत्र एकेन पिण्डपातनिहारकेनाति एवं भन्तेति कोते ते ते भिक्खु भगवतो पठिश्रुत्वा නාස්තකෝචි භගවන්තන් උපසංකමතිී අ්‍ය්‍ර ඒකේන පිින්්ඩපාත නහාරකන අතෙකෝ අවසු භගවාතස්ස තේමා සස්්‍යච්චයන පටිසල්ල නාවෘ්ටිත भිক্ষු ආමන්තේසිී සचේවෝभිক্ষවේ, අ्यतिथिया පරි්බාජක ඒවම්ප්චയු පතම නවසු විහාරන සමනගෝතम වසාवा සම්බවල ව්‍යසිति ඒවම්पु्ठ තුुम्ම भිखවේ තිසං අ्यතිथियाනම් පරි්බාජකන ඒවं්‍යකරಯथे karena Ana panasati sama dina ko ausobagawawasaawasan baulang wiya Siiti Idahamhikhwe satu asesami satu pasesami digangwa ases Santo digang asesami tip pajanami. ගङवा පස santoतदගම් පසसाමති පජनाම ප සගनु ප අසसाමති सखති පसाගनु ප අසसामिති පජनाම පसाගन ප පසසිसाමති පජනම yang ngiταම් भखව सम्म वदमानो वदेये अर्यविहारो इति ब्रह्मविहारो इति पि तथा गतविहारो इति पि आनापानसतीसमाधिन् सम्म वदमानो वदे अर्यविहारो इति येते भिक्खवे, भिक्खवे सेख अपमत्त मानसा अनुत्तरं योगक्खेमं पत्यमाना विहरन्ति तेसं आनापानसति समाधिभावितो बाहुलिकत आसवानङ्खयाय संवर्तते ये च खो ते भिक्खवे भिक्खु अरान्तो खिना स कथकरणीय ओहितभार अनुपत्सदत्थ परिखीन भव संयोजना सम्मधन्य विमुक्ता तेषाम् आनपान सति समाधिभावितो बहुलिकत दिष्ठधम सुखविहाराय चैव संवर्तते सति सम्पजन्याय च यङ्ितं भिक्खवे संम वदमानो वदेये अर्यविहारो इति पिब्रह्मविहारो इति पि तथा गतविहारो इति पि आनापानसतिसमाधिं संम वदमानो वदेये अर्यविहारो इति पिब्रह्मविहारो इति पि तथा इमिनाखो आउसो महानाम पर्यायेण वेदितव्यं यथा अन्यो वसेखो विहारो अन्यो तथा गतविहारोऽ आनन्दसूत्तम् अथ खो आयस्म आनन्दो येन भगवते नुपसङ्गमी एकमतानिषिनुखो आयस्म आनन्दो भगवन्तं तदवोचे। अतिनुखो भन्ते एको धम्मो भावितो बहुलिकतो चत्तारो धम्मे परिपूरेति चत्वारो धम भाविता बाहुलिकथा सप्तधम्ये परिपूरयन्ति चतधम्मा भाविता बाहुलि कथा द्वे धम्ये परिपूरयन्ति ते अतिखो आनन्द एको धम्मो भावितो बाहुलिकत चत्वारो धम्ये परिपूरेति चरो धर्म भाविता बहुलिकथा सप्त धाम् परिपूरयन्ति सप्त धर्म भाविता बहु कथा द्वे धे परिपूरयन्तीति कथमुपनभन्ते एको धर्मो भावित बहुलिकत चत्वारो धम्मे परिपूरेति चत्वारो धम्मा भाविता सत्त धम्मे परिपूरेति सत्त धम्मा भाविता बाहुलिकथा द्वे धम्मे ती आनापान सति समाधिको आनन्द एको धर्मो भावित बाहुलिकत चत्तारो सतिपठाने परिपूरेति चत्तारो सतिपट्ठाना भाविता बहुलिकथा सप्तभुजङ्गे परिपूरयन्ति सप्तभुजङ्गा भाविता विज्जा विद्याविमुक्तिं परिपूरयन्ति कथं भावितो च आनन्द् ... ಆනාපන සති සමාधिक පथම්भाාविතෝචආනන්ද ආනාපන සති සමාधि කथම්බවලිකතුು චता සති පठाන පරිपूරේති ඉधානන්ද भික් අරഞ्यගතोවා रखමුूලගතोවා සුඥගාරගතුවා. सggaनुपासीपातसीसामीति सखतीयासමन समय आनंद भिदghanङवा अत santoदghan अतसामीति प जानाथदghanवापात santoदghanपातसामीति प जानाati සय පටසවෙदी පසभya kayasan ක nga सsisसाමති සිखති ප සभang kayasan ක පසसाමති सखති කායකनु පස්ස අනද भutaස්ම සමයේ වරतಯ tapi සපජनसाatiमा विनयलोके अभिज्जादोमनसङ्गीसहेतु आयन्यतराहम् आनन्द् एतं वदामि यदिदङ् पश्चा सङ्ग तस्मात् आनन्द् काये कायानुपशि भिक्कु तस्मिन् समये विहरति आතාපි සම්පජානෝ සතිමාවිනය ලෝකෙ අභि්්‍යාදෝමනසං යස්මින් සමයේ ආනන්ද भික්කුපීති පටිසංවේදී අස්සශස්සාමි තිසිক্ষති तुख පටිසංවේදී इත සංखाර පටිසංवेේදී, पशं भयं चित्तसंखारं अस्य वेदनासु वेदनानु पश्य आनन्द भितस्मिन् समये विरति या तापि सम्पजनु सतीमा विनेय अङ्किसहेतु वेदनान्यतराहम् आनन्द। एतं वदामि यदिदङ्गं साधुकं मनसिकारं। तस्मातिहानन्द। वेदनासु इनन्द वेदनासु वेदनानुपश्ये तस्मिन् समये विहरति आතාපි සම්පජානු සතිම විනයලෝකෙ අභिज්්‍යාදෝමනසං යස්මින් සමයේ ආනන්ද भික්කුචිත්ත පටිසංවේදි අස්සශिස්සාමීති සිক্ষති අभිප්පමෝදයංචිත්තං සමාදහංචිත්තං, विमोचयञ्चित्तमस्य शिष्यामीति सिक्षति विमोचयाञ्चित्तं पश्य शिष्यामीति शिक्षति चित्ते चित्तनु आनन्द भिक्खु तस्मिन् समये वियरति या तापि सम्पजानो सति मा विनीय लोके अभिज्यादो मनः सङ्किसहेतु नाहं आनन्द मुट्ठसतिस्स सति स् असम्प जानस्य आनापान सति समाधिभावनां वदामि तस्मात् आनन्दित्ते चित्तनुपश्यभि समये विहरति आतापि सम्प सतिमा विनेय लोके अभिज्दो मनः स යसමन समයේ आනද भिकुवाනचानपासी අසසිसाමීති सिক্ষති विරගनु පसी निरोධानु ප පටिනි सग्ञාनुपा අස සිिसाමति සිखති පටिනි सग्ञनु ප පස සිसाමति सिক্ষති धर्मेषु धम्मनुपश्य आनन्द भिक् तस्मिन् समये विरति या तापि सम्पजनु सतीमाविनय लोके अभिज्याधोमनः सन् सोयन्तं कोति अबिज्जाधोमनः सनं पानं सम्पन्नय दिश्वा दिस्वा साधुकम् अजुपेक्षितवति तस्मात् इनन्द धर्मेषु धम्मानुपश्य भिक् कुतस्मिन् समये विरति आतापि सम्पजानो सतिमा मा लोके अभिजादौ मनसङ् एवं भावितु खो आनन्द् आपानसती समाधि एवं बहुलिक तिपठानि परिपूरति कथं भाविता च आनन्द चत्वारो सतिपठाना कथं बहुलिकथा सप्तबुज्यङ्गे परिपूरयन्ति यस्मिन् समये आनन्द भिक्काये कायानुपश्य विरति उपठिता तास््यतास्मीिन समय सातयोतीिया समु्ठा यास्मीन समय आनंद्य भिकुनु उपठिता सातियतीिया समु्ठा सातिसबोजझंगोतास्मीन समय भिकुणु आराद्ध होती साति सबोज जगनतास्मीिन समय भिकुभावेथी. सति सम्भोज्यङ्ग तस्मिन् समये भिक्खुनो भावना परिपूरिं गच्छति सो तथा सतो विहरन्तो धम्मं पञ्चाय पविचिनति पविचरति परवीमांसमापजति यस्मिन् समये आनन्द् भिक् तथा सतो विहरन्तो तं धर्मं पञ्चाय पविचिनति पविचरति परिवीमांसमापजति धर्मविचे सम्भुजङ्गो तस्मिन् समये भिक्क नो आरब्धति धर्मविचे सम्बुजङ्गं तस्मिन् समये भिक्कु भवेति धर्मविच सम्भुज्यङ्ग तस्मिन् समये भिखु भावना परिपूरिं गच्छति तस्य तं धर्मं पण्याय पविचिनतु पविचरतु परिवीमां समापजतु आराधं होति विर्याङ्लीन यस्मिन् समये आनन्दे भिक्कु नु तन् धम्मं पन्याय पविचिनु पविचरतु परिवीमांसमापजतु आरद्धं होति वीर्यङ्गलीनं गो तस्मिन् समये भिक्खुनो भिक्नु आरहूति गं तस्मिन् समये भिक्कु भावेति गो तस्मिन् समये भिक्खुनो भाාවना පරිपूರග්ಚති ආරදධවිරಯස පජති පීති නිराමිසා යස්මින් සමයේ ආනන්ද भිക്കුණ ආරද್ධවිරಯසಉපපජති පීති නිරමිසා ඉති සබජග තස්මින් සමයේ भිക്കුණು ආරද್্য होती प्रीतिसम्बुद्धङ्गं तस्मिन् समये भिक् भावेति प्रीतिसम्भुज्यङ्गो तस्मिन् समये भिक्खुनो नो भावना परिपूरिं गच्छति प्रीतिमनस्य कायोपि पशम्भति चित्तमपि पशम्भति यस्मिन् समये आनन्द् भिक्खुनो भिक्नु प्रीतिमनस्य कायोपि पशम्भति चित्तमपि पश्चम्भति पश्चाद्धिसम्भोजङ्गो तस्मिन् समये भिक् नो आरब्धोति पश्चाद्धिसम्भोजङ्गं तस्मिन् समये भिक्कु भावति पश्चाद्धिसम्बुजङ्गो तस्मिन् समये भिक्खुनो भावना परिपूरिं गच्छति सद्य काස सुुखिनों चित्තන් समाधयති यास्මन समයේ आනන්ද भकුණ පස්सद्य कायස्य सुुखिनों चित्තං समाधयती समाधि सबोज झंगो तස්මन समय भिकण අराद्ध समाध्य होती समाdhiि सबोज जागनतास्මन समय भिक भावेथी समाधि सबोज झंगोतास्මिन समय भिकन भावनापारिपुरिingक्षती सौता थाा समाहितचितन साधक आजुपे कििता होती यासමन समय आनंद भिक् तथा समाहितं चित्तं साधुकम् अध्युपेक्षितः होति उपेखा सम्भुज्यङ्ग तस्मिन् समये भिक् नो आरब्धी उपेखा सम्भुज्यङ्गं तस्मिन् समये भिक्कु भावेति उपेखा सम्बुज्यङ्ग तस्मिन् समये भिक् भावना परिपूरिं गच्छति යස්මින් සमයේ ආනන්ද बිखවේදනසු किතේ ධම්ම සधම්वाනු පස්ස වියරති උපठිතාතස්තස්මින් සमයේ සතිಯෝතිය සमु्ठा යස්මින් සमයේ ආනන්ද भිकුණු උපঠිतासाथಯතියसामु्ठा. Sa sambo janggo tasmin sama ye bikuno arad ho Sa sammbo jangan tasmin sama ye biku baweti Sa sammbo janggo tasmin sama ye bikunoभावna pari puring gaceti sutatatha samahitan citan sade kita ho यस्मिन् समये आनन्दे भिक्खु तथा चित्तं साधुकम् अजुपेक्षितः उपेखा सम्भोजङ्गो तस्मिन् समये भिक्खुनो आराद्धो होति। उपेखा तस्मिन् समये भिक् भवेति upपේखा සබोझග තස්මින් සमय भික්कුණ भाාවනपाරිपूరిංග්චති ඒවාම් भाविතख आනंद චతර සතිපठाන ඒවාම් බहුලි කතා සබझගේ පරිपूරෙන්ती කතම්भाविතාच आනන්ද සබජග කතම් බවල කතාවිजජ විමුติం පරිपूරथ ඉधනंद भुसाති සम्බජංගම්भाविති विකनिతතං විරග निश्ಸಿතන් निरोෝධ निष್थిතංගසග පරිणමि upපේखा සබජංගම්भाविති විවේක නිස්සිතං විරාග නිස්සිතන් නිරෝධ නිස්සිතං ගොස්සග පරිනාමින් ඒවම්භාවිතාකො ආනන්ද සත්තබොජ්ජංගා ඒවම් බෞවලිකතා විද්ජාවිමුත්තිින් පරිපුරෙන්තිති දතිය ආනන්ද සුත්තන් अतखो खो आयस्मा आनन्दो येन भगवा ते नुपशङ्गमी एकमन्त खो आयस्मन्तं आनन्दं भगवा एतदवोचे अथिनु खो आनन्द एको धम्मो भावितो बहुलिकतो चत्तारो धम्मे परिपूरेति चत्वारो धम्मा भाविता बहुलि कथा सत्यधम्मे परिपूरयन्ति सत्यधम्मा भाविता बहुलि कथा द्वे धम्मे परिपूरयन्ति ते भन्ते धम्मा अत्थानन्दे एको धम्मो भावितो बाहुलिकतो चत्वारो धम्मे परिपूरेते र धমমা भाविতা बলি කता स्य धমমে পাරිपूथসা्य धমমা भाविতা बहলিকাता বেधমমে পাරිपूරथी කमच আनදে एक को धমम भाविত बলিকাত चत्वारो धम्म भाविता बाहुलि सत्य धम्मे सत्यधम्मे परिपूरन्ति सत्यधम्म भाविता बाहुलि कथा द्वे धम्मे परिपूरन्ति आनापान सति समाधि आनन्द एको धर्म भावितो बाहुलिकत चत्वारो सति पठानि परिपूरेति चत्वारो सतिपठा न भाविता बहुलीकथा सत्यभुजङ्गे परिपूरन्ति सत्यभुज्यङ्गा भाविता बहुलिकथा विद्याविमुक्तिं परिपूरयन्ति कथं भावितो चानन्दे सति समाधि कथं बहुलिकत සත්తර සතිපठානே පරිपूරති ඉধাනන්ද भික්කු අර්ഞ्यගතුවා ඒවම්භාවිතखො ආනන්ද ස्यබජ්ජංග ඒවම්බවුලිකතා විද්ජාවිමුತින් පරිපුूරතති. या था පරිම සත්තন্ত ඒවං විধাරතබබు බිख සත අතක සම්බවුල भිক্ষු යන භගවා තේනු පසංකමින්සු एकमन्तानिषिनाखो ते भिक्खु भगवन्तं एतदवो चुङ अत्थिनुखो भन्ते एको धम्मो भावितो बहुलि कतो चत्वारो धम्मे परिपूरेति चत्वारो धम्मा भाविता बहुलि कत सत्य धम्मे परिपूरयन्ति सप्तधमो भाविता बाहुलि कथा द्वे धम्मे परिपूरयन्ति ते अथ्यभिक्खवे एको धम्मो भावितो बहुलि कथं चत्वारो धम्ये परिपूरयति चत्वारो धमो भाविता बहुलि कथा सप्तधम्ये परिपूरयन्ति धम्্ भाविता බहলি කताद धम्মে পাරිपूරथती කमो भන්তে एक धम भाविত බहলি කতो चता धम्মে পাරිपूරति ता धम्মা भाविতা බहলি කතා සत धम्মে পাරිपूරथ सत्यधम्मा भाविता कता द्वे धम्मे परिपूरयन्ति ते सति पानापानसतिसमाधिको भिक्खवे एको धर्मो भावितो बहुलिकथौ चत्वारो सतिपठाने परिपूरेति चत्वारो सतिपठाना भाविता बहुलिकथा सप्तभुजङ्गे परिपूरयन्ति सप्तभुज्यङ्गा भाविता बहुलिकता विद्याविमुक्तिं परिपूरयन्ति कथं भावितो च भिक्खवे आनापानसतिसमाधि कथं बहुलिकतौ चत्वारो सति पठानि परिपूरयति इह भिक्खवे भिक्खु अरण्यगतो वा एवं भाविता खु भिक्खवे අතබො ජංග ඒවම් බහුලි කත වෙද්ජාවිමුොත්තිම් පරිපूරෙන් තිීති दूතියभිক্ষ සුත්තන් අතක සම්බහුල भිক্ষෝයන භගවා තේ නොප සංකමින්සු एकमन्तानिषिन्ये खो खोते भिक्खु भगवा एतद्वोचे अतिनुख भिक्खवे एको धर्मो भावितो बहुलिकतो चत्वारो धम्मे परिपूरेति चत्वारो धम्मा भाविता बहुलिकथा सप्तधम्ये परिपूरयन्ति सप्तधम्मा भाविता बहुलि कथा द्वे धम्ये परिपूरयन्ति ते भगवन्मूलकानुभन्ते धम्मा अतिखभिक्वे एको धर्मो भावितो बहुलि कथो चत्वारो धम्ये परिपूरेति चत्वारो धर्म भाविता बाहुलि कथा सप्तधम्मे ्य धमा भाविতা බहলি කतादवे धम्মে পাරිपूती कमोचभखව एक को धम्म भाविত බहुলি कতोचतार धम्মে পাරිपूতি चतार धम्্মা भाविতা බहुলি කता स्य धम्মে পাරිपूरन्ती सप्तधम्मा भाविता बहुलि कथा द्वे धम्मे परिपूरयन्ति आनापान सति समाधिको भिखवे एको धम्मो भावितो बहुलि कतो चत्वारो सतिपठाने परिपूरेति चत्वा सतिपठाना भाविता बहुलि कत सप्तभुज्यङ्गे परिपूरयन्ति तत् बुज्यङ्गा भाविता कता विमुत्तिं परिपूरयन्ति कथं भावितो च भिक्खवे आनापानसतिसमाधिः कथं बौलिकतौ चत्वारो सतिपठानि परिपूरेति इद भिक्खवे भिक्खु अरण्यगतो वा रुखमूलगतो वा गतो वा සිදपा kangઆ जव jeungकायाම් පनीधय පරිमुख साති පठप ස අසसा පසसा පटනිसाගनु පස අසसाමති सखති පसाගनु පස පසසිसाමති सखති despatch yasමन समयभख्यව बिु digangwasan digang asසसाmति pajaati digangwa pas san diga pasसाamiiti pajaatiරसवा सबयपासवेदी passambahang kaasan sekarangang assisसामिति सखति पश भयङ्कायशङ्कारं पश्य शिष्यामीति सिखति काये कायानुपश्य भिक्खवे भिक्खु तस्मिन् समये विहरति आतापि सम्पजानुसति मा विनेय लोके अभिज्धो मनः सङ् तङ्किसहेतु भिक्खवे ඒतං වදම අदिद අसा सපස सං තස්माතිය भिखවේ आएකායन පස්ස भिක්कු තස්මन समයේ වරති आතपि සපජනो සතිमाවිनेයලෝක අभि्झा दोोමනसං යස්මन समයේ भिखවේ बිক্ষපීති පටිසංवेදී අසසිසාමීති සිক্ষති සख පටිසංवेදී කිත සಖර පටිසංवेදී පස් සभයංචිත්್ತ සංಖරం අසසිසාමීති සිক্ষති ප සම්भයංචිත් සංಖරම් පස සිిසාමීති සිক্ষති වදනා සු වේදනානු පස්ස भිखවේ भिक्खु तस्मिन् समये वियरति आतापि सम्प जानो सति मा विनय लोके अभिजादो मनःसङ् तङ्किसहेतु वेदनान्यतराहं भिक्खवे एतं वदामि यदिदं अशासपा शानं साधुकं मनसि कारम् तस्मात् भिक्खवे වේදනාසු වේදනානු පස්සී भික්කු තස්මින් සමයේවිහරති ආතාපි සම්පජානු සතිමාවිනෙයලෝකෙ අභි්ඥාදෝමනස්සං යස්මින් සමයේ भිক্ষවේ භික්කු චිත්ත පටිසංවේදී අස්සසිස්සා මීති සිক্ষති. Ab pemodaan cing samahang cing vimo cayan cing as si siख vimoyan ciang pas si siखति ciनपाभखව बखु taම समयर आtapi sampaijaन Satima विनय लोके अभिज्जादो मनः सङ् तङ्किस हेतु नाहं भिक्खवे मुठः सति स असम्पजानस्य आनापानसति समाधिभावनां वदामि तस्मात् ह्य भिक्खवे चित्ते चित्तानुपश्ये भिक् तस्मिन् समये विहरति आतापी සම්පජन साතිमाविने यලෝක अभिजझादोමනसං යස්මन समයේ भिखව बिखु අनिචनु පස්सी අස ससाමීති सखති विරගनु පसी निरोධान පसी පටිනි සගගාनු පස්ස අසසිिසාමීති සිिखති පටිනි සग्ञාनු පස්ස පසසිिසාමීති සිिক্ষති ධම්මේ सुුधම්මාनු පස්ස भिखවේ भिক্ষु තස්මन සමයේ වියරති ආතපि සම්පජනු සතිमा විනයලෝකෙ අභि්‍යාदෝමනසං. सोयन्तं होति अभिज्दोमनः सह पहानं तम्पन्न्याय दिश्वा साधुकम् अजुपेक्षिता होति तस्मात् इह भिक्खवे धम्मेषु भिक्खु तस्मिन् समये विहरति आतापि संपजानो जानो विनेय लोके अभिज्जादोमनः सन् ඒवंभावितख भिखව आनापानसाතිसमाधि ඒවंබවকাतो चतासातिপাठानेपाරිपुරथ කथंभाविताच भिखව चतासातिপাठाना कथमබ කता स्य बझගේे পাරිपूරती, यस्मिन् समये भिक्खवे भिक्ष्काये कायानुपश्य विरते उपठिता तस्य तस्मिन् समये सति ह्योति यस्मिन् समये भिक्खवे भिक्ष् नु उपठिता सति ह्योति असं सति तस्मिन् समये भिक्खु होति सति सम्बुध्यङ्गं तस्मिन् समये भिक्कु भावेति सति सम्बुध्यङ्गो तस्मिन् समये भिक्क नो भावना परिपूरिं गच्छति Sato तथा सतो विहरन्तो Panyaya धर्म्याय पविचिनति पविचरति परिवीमांसमापजति यस्मिन् समये भिक्खवे भिक् तथा सतो तु विहरन्तु तं धम्मं पञ्ञाय पविचिनति पविचरति परिवीमांसमापजति धम्मविचे सम्बुजङ्गो तस्मिन् समये भिक्खुनो नु धम्मविचे धर्मविचे सम्बुज्यङ्गं तस्मिन् समये भिक् भावेति ධම්ම විචය සම්බ झంගෝ තස්මින් සමයේ भික්කුණ භාවන පරිපූරං ග්क्षති තස්සතන් धම්මම් ප්ඥාය පවි්චිනතු පවිචරතු පරිවීමන්සමපජ්ජතු ආරදධංහෝ තිවිරියం අසල්್ලිනං යස්මින් සමයේ भිক্ষවේ तं भिखुनो तन्धम्मं पञ्चाय पविचिनतु पविचरतु परिवीमांसमापाजतु आरद्धं होति वीर्यं मसल्लीनं गो तस्मिन् समये भिक्खुनो आरब्धो होति वीर्यसम्भोज्यङ्गं तस्मिन् समये भिक्खु भावेति විරිය සම්බ झංගෝ තස්මින් සමයේ भික්කුණ භාවන පාරිපූරිංගච්චති ආරද්ධවිරියස්ස උප්පज්ජති පීති නිරාමිසා යස්මින් සමයේ भිক্ষවේ भිකුණු ආරද්ධවිරියස්ස උපපජ්ජති පීති නිරාමිසා प्रीतिशम्भोजङ्गो तस्मिन् समये भिक् नो आरब्धोति प्रीतिशम्भुद्धङ्गं तस्मिन् समये भिक् भावेति प्रीतिसम्भुजङ्गो तस्मिन् समये भिक्खुनो भावना परिपूरिं गच्छति प्रीतिमनस्य कायोपि चित्तं चित्तमपि पश्सम्भति यस्मिन् समये भिक्खवे भिक्खुनो प्रीतिमनस्य कायोपि पशम्भति चित्तमपि पश्चम्भति पश्चाद्धिसम्भोजङ्गो तस्मिन् समये भिक्खुनो नो आरब्धोति पश्चाद्धिसम्भोजङ्गं तस्मिन् समये भिक्खु भावेति सद्धि सबोज्झंगो तस्මन समय भिकुणु बाාවना पाරිपूरिंगाचति पसदध्य काय ससुखिनों चित्තन समाधयती यस्මन समයේ भिखවේ भिकुनपासद्य कायाससुखिनों चित्තन समाधयती समाधि सम्बोज्यङ्गो तस्मिन् समये भिक्नु आरब्धोति समाधिसम्बोजङ्गं तस्मिन् समये भिक्खु भावी समाधिसम्बुजङ्गो तस्मिन् समये भिक् नु भावना परिपूरिं गच्छति सो तथा समाहितं चित्तं साधकम् अजुपेक्षितो यस्मिन् समये भिक्खवे भिक्खु तथा समाहितञ्चित्तं साधुकम् अजुपेक्षितः होति उपेखा सम्भुज्झङ्ग तस्मिन् समये भिक्खुनो नो आरब्ध होति उपेखा सम्भुज्झङ्गं तस्मिन् समये भिक् भावेति උපේखा සම්බෝ්ජංගෝ තස්මින් සමයේ भික්කුණු භාවන පාරිපූරංගච්චති යස්මින් සමයේ भිক্ষවේ බිক্ষවේදන සු චිත්තේ ධම්මේ සුधම්මානු පස්සි වීරති උපට්ටිතා තස්සතස්මින් සමයේ සතිෝතිය සම්මුටठा. यस्मिन् समये भिक्खवे भिक्खुनो उपाट्ठिता सतेयोतिय सम्मोठ्ठा सतिसंबोञ्जङ्गो तस्मिन् समये भिक्खुनो आराद्धोति सतिसंबोञ्जङ्गं तस्मिन् समये भिक्ख भावेति सतिसंबोञ्जङ्गो तस्मिन् समये भिक्खुनो भावना परिपूरिं गच्छते तो तथा समाहितां चित्तं साधकं अज्जुपेक्खिता होती यस्मिन् समये भिक्खवे तथा समाहितां चित्तं साधकं अज्जुपेक्खिता होती उपेखासं्वज्जंगो तस्मिन् समये भिक्खुनो आरद्धोति upपේखा සम्බोද ජංගන්තස්මन समय भिක්ुभाාවති උपේखा සम्බज ජංගෝතස්මन සमයේ भिकुුණ භාවनापाරිपूරංගච්चති ඒවාම් भाාविताखभिক্ষවේ चताරसाතිප्ठන ඒවාම් බවුලිකතා සබොජගේ පරිपूරन्ති කथම්භාවිතාච भිखවේ සබොජ්ජංගා කथම් බෞලේ කතාවිද්ජා විමුත්තිෙන් පරිපුूරන්ති ඉधභිखවේ भික්කुසති සම්බොද්ජංගම්භාාවති විवेේක නිश्සිතං විරාග නිश्්‍යතන් නිරෝධ නිश्थතං ගොස්සග්‍ය පරිणමින් උපේखा සම්බොජ්ජංගම්භාාවති, විවේක නිසිතං විරාග නිස්සිතන් නිරෝධ නිස්සිතං වොස්සග පරිणමින් ඒවම් භාවිතාख भිক্ষවේ සතබොජ්ජංග ඒවම් බෞලි කතා විද්ජාවිමුත්තිින් පරිපූරෙන්තිති සංයෝජන සුතං අනාපානසති සමාධි भිক্ষවේ භාविතෝ බෞලිකතු සංයෝජන පානාය සංවතති කතම්භාවිතෝච භිক্ষවේ ආනාපානසති සමාධිකथම් බෞලකතු සංයෝජන පහනාය සංවතති ඉදभික්खවේ, भिक्खु अरण्य गतो वा रुखमूलगतो वा शून्यागरगतो वा पट्नि सगन् पश्य पश्यसि समिति सिखति एवं भावितुख भिक्खवे आनापानसती समाधि एवं बाहुली कतु संयोजनपहनाय संवत्तिथि anu saya sutang sati samadhi bhikkhave anu saya ya sangvatte titi adhana sutang ආනාපානසති සමාධි භික්खවේ අධධාන පරි්ඥාය සංව්‍ය्यතිති ආසවක්खය සුතන් ආනාපානසති සමාධි භික්खවේ ආසවානංखයාය සංවත්්‍යතිති இමානිතිනි සුත්තානපි අතා සංයෝජන සුත්තං විත්තාරී තබ්බානී ආනන්ද වක්ගෝදුතිියෝ ත්‍රද්ධානං Canනගlang kangකya ஆනන්දන පරදුවේ भකු සයජනනु සය අධනමසවයොති අපනangයang सත अ්‍රವगගुदධන ඒधම්म आනදති दචವගঞ सुුදेසිता आना පනස් संයු्येමනිनाधම් साමनाथी